ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओम विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्यता प्रधानपुरुषेश्वरः नारसिंहोपश्रीमान् केशवः पुरुषोत्तमः सर्वशर्वस्वस्थानुर्भूताधिर्द्रव्ययः सम्भवो भावनोभर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनोधाता विधाता धातुरोत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभु विश्वकर्मामनुस्त्वष्टास्तविष्टस्तविरोध्रुवः अग्रायुषाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्य ककुब्धाण पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षकृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्म विश्वरिताः प्रजाभवः सह संवत्सरो व्यालः प्रत्यय सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धि सर्वादृच्युतः वृषाक प्रमेयात्मा सर्वयोग विनिसृतः वसुरसमनः सत्यस्मात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वर्योनिशुश्रवाः अमृतः शाश्वतस्थानरोपरारोह महातपाः सर्वगः सर्वविद्भानुस्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुरतरंष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर जगदादिजः अनघो विजयोजिता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः सुचिरोर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नेमो यमः वेद्यो वेद्य सदा योगी विरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशोपश्रीमानमयी आत्मा महाजर्धृक् महेश्वासो मयि भर्ता श्रीनिवास सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविताम्बतिः मरीचिरदमनो हंसस्वपर्णो भजगोत्तमः हिरण्यनाभसुतपाः पद्मनाभः प्रजापतिः अमृत्य सर्वदृक्सुं वसन्नादा सन्निमास्थिरः अजोदर्मर्शनशास्ताभिसुतात्मा सुरारिः गुरुर्गुरुतमोधाम सत्यसत्यपराक्रमः निमिषो निमिषस्त्रविवाचस्पतिरुधारधीः अग्रणग्रामनिश्रीमान्यायोनिता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा समृतः सम्प्रवर्तनः अहः संवर्तको वह्निरनीलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कृता सत्कृतसाधुर्जन्मरनारायणो नरः असङ्ख्यो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थसिद्धिसङ्कल्पसिद्धिदसिद्धिसाधनः वृषाही वृषभो विष्णु वृषप्रभा वृषोदरः वर्धनो वर्धमानश्च वियुक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शपविष्टप्रकाशणः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुधभो भानुशशबिन्दुसरेश्वरः औषधं जगतस्यैतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनोदलः कामः कामकृत्कान्तः कामः कामप्रदः प्रदुः युगादिकुर्युगाभरतो नैकमायो महाषणः अदृश्यो व्यक्तरूपश सहस्रजिततन्तजित इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृषः क्रुधः क्रुधकृत्कृतायुषबाहुर्मैधिरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादितिव पुरन्दरः अशोकस्तारणस्तारः शूरश्चौरजनेश्वरः अनुकूलशतावर्तः पद्मीबुधुर्वेक्षणः पद्मनाभोर्विन्दाक्ष पद्मगर्भशरीरध महर्दुर्दोर्धात्माक्षो गरुडध्वजः अतुलशरभो भीमसमयुज्ञ हरिहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समृतञ्जयः विक्षरो रहितो मार्गो हेतुर्धामोदरस्सः महीधरो महाभागो वेगवान् मिताशनः उद्भवक्षो वनोदेव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहणौघः व्यवसाय व्यवस्थान संस्थान स्थानतुध्रुवः परर्हि परमस्पष्टस्तुष्टपुष्टसुवेक्षणः रामो विरामो विरजो मार्गो नयो नयोन्यः वीरशक्तिमतान् श्रेष्ठो धर्मो धर्मोत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रथुः हिरण्यगर्भशत्रुगुणो व्याप्तो वायुर्दोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानो प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महार्धनः अनिर्विन्नस्तविष्टो भूर्धर्मयुपमहामखः नक्षत्रनेमिर नक्षत्रिक्षमक्षामस्समहीयनः यद्येज्यो महिज्यश्च क्रतुसत्रमृताङ्गतिः सर्वदर्शि मुक्तात्मा सबज्ञो ज्ञानमुत्तमं सुहृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृद मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनश्वपशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सीरत्नगर्भो धनेश्वरः धर्मगुब्धर्मगुद्धर्मि सदसच्छरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गपस्त्रीमि सत्वस्य सिंहोभूतमहेश्वरः आदिदेवो महादेवो देवेशो देवृद्गुरुः उत्तरोगोपतिरगुप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृत्भोक्ता कवीन्द्रो भूरिदक्षिणः
सोमपोमृतपस्सोमपुरुजित्पुरुषोत्तमः विनयोजय सत्यसन्धोदाचार्य साधुताम्पतिः जीवो वनीता साक्षी मुकुन्दमितविक्रमः अम्भो निधिरनन्तात्मा महोदधशयोऽन्तकः अजो महारः स्वाभाविजितामित्रप्रबोधनः आनन्दोनन्दनन्दधर्माधिविक्रमः महर्षिकपिलाचार्यकृतज्ञो मेदिनीपतिः त्रिपदिस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दसुशरणः कणकाङ्गदी गुह्यो गभीरगहणो गुप्तश्चक्रगदाधरः वेदास्वाङ्गो जितकृष्णधरशङ्करचनुच्युता वरुणो वारुणो वृक्षपुष्कराक्षो महावनाः भगवान् भगानन्दी वनमाली हलायुधा आदित्यो ज्योतिरादित्या सहिष्णुगतिसत्त्वः सुधर्णवाखण्ड परशुरदारुणो द्रवणप्रदः दिवस्वक्स्रवदर्गव्यासो वाचस्पतिरयोनिजः त्रिसामासामकस्सामनिर्वाणं भेषजं भिषक सन्न्यासकृतस्वशान्तो निष्ठाशान्त्यप्रायणं शुभाङ्गः शान्तदस्रष्टा कमलः कमलेशया गोहितो गोपतिर्गुप्ता वृषभाक्षो वृषप्रिया अनिवर्ति निवृत्तात्मा संक्षिप्ता क्षमकृक्ष्वः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमदाम्बरः श्रीधर श्रीच श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्री श्रीमालंकोदरयाश्रया शक्षस्वङ्ग सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कृतिश्छन्न संशयः उदीर्ण सर्वतश्चक्षुरणीश शाश्वतस्थिरः भूषयो भूषणोभितिर्वशोकशोकनाशनः अर्चिष्मान्नर्चितकुम्भो शुद्धात्मा वशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मुतविक्रमः कालनेमिनि आवीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशवहारिः कामदेव कामपालः कामीकन्दकृतागमः अन्यर्देशो पर्विष्णुर्वीरोणन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मद्यो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा मोहरः महाक्रतुर् महायज्वा महायज्ञ महाहवि स्तव्यस्तव प्रियस्तोत्रस्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तनामयः मनोजवस्तीर्थकरो वसविता वसप्रदः रसप्रदो वासुदेव वसुरसवनाहविः सद्गति सत्कृतिः सत्ता सद्भूति सत्प्रायणः शूरसेनो युधिष्ठिरः सन्निवासो संयामणः भूतावासो वासुदेव सर्वासु नलयो नलः दर्पः दर्पदो दृप्तो दृढोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एकोनैकः स्वः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः स्वर्णवर्णो हिमाङ्गवराङ्गश्चन्द्राङ्गदी वीरः विश्वशून्यो घृताशीलखिलश्चलः अमाणीमाणधोमन्यो लोकस्वामी त्रिलोकधृग सुमेधामे जयोधन्यो सत्यमेधा धराधरः तेजो वृषोज्जितिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गजाग्रुजः चतुर्मूर्तिश्चतुर्बाहो चतुर्विभः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तुप्रदनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नाभः सुलोचनः अर्पो वायन सरस्रङ्गे जयन्तः सर्वविजयी स्वर्णविन्दरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमतः कुन्दरः कुन्दः परिजन्यः पावनो निलः अमृतांशो मृतवोप सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजत् शत्रुतापणः न्यग्रोधोदुम्बरो श्वत्थश्चानूरान्ध्रणिशूदनः सहस्रार्तिरसप्तजिह्व सप्तयदा सप्तवाहनः अमूर्तिर्णभोचिन्त्य भयकृतभयनाशनः अनुरबृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रम श्रमण क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिताधमः अपराजित सर्वसो नियन्ता नियमो यमः सत्त्वान् सात्विक सत्यधर्मपरायणः अभिप्राय प्रियार्होरः प्रेकृत् प्रीतिप्रथनः विहाय सगतिर्ज्योति सुरुचिर्हुतभुग् विभुः रविर्वरोचनः सूर्यस्य वेदार विलोचनः अनन्तो हुतभुत्पोक्ता सुखदो नैकुजो गृजः अनिर्विण्ण सदामनिशीलोकाधिष्ठानमत्वतः सनात्सनातनतमः कपिलः कपिरप्ययः स्वस्ति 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 भुक् स्वस्ति दक्षिणः आरोदः कुण्डली चक्रे विक्रम्योजितशासनः शब्दादिक शब्दशः शशिरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमणावरः विधिवत्तमो विधवय पुण्यश्रवणकीर्तनः उत्तारणो दुष्क्रियः पुण्यो दुष्टो प्रणाशनः वीरः रक्षणः सन्तो जीवनः परिवस्थितः अनन्तरूपो नन्तरस्थितमन्योर्भयापः चतुरस्त्रोकभीरात्मविदुषो व्यदिशो दिशः अनादिर्भुर्भो लक्ष्मीसुविरोचिताङ्गदः जननो जनजनमाधर भीमो भीमपराक्रमः आधारणलयोधाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पुनः प्रमाणं प्राणलीलः प्राणभृत्पादजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिकः भूर्भुवः स्वस्तुरस्तारसविता प्रपितामहः यज्ञो यज्ञवचरेजवायज्ञाङ्गो यज्ञवाहन यज्ञभृत्यज्ञकृद्यज्ञ यज्ञसाधनः यज्ञान्तक्रोध यज्ञकुय्यमन्नमन्नादैव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदन स्रष्टाक्षितिष पापनाशना शंखवृंदन केचकरी शारंगधर्म गदाधरः रथांगवायन रक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम